श्रीजगदम्बायै नमः। अत एकादशोऽध्यायः। व्यास उवाच तथा गदेषु देवेषु काव्यः तान् प्रत्युवाचः ब्रह्मणा पूर्वमुक्तं यत् शृणुध्वं दानवोत्तमाः। विष्णुः दैत्यवदे युक्तः हनिष्यति जनार्दनः वराहरूपं संस्थाप्य हिरण्याक्षः यथा हतः यथा नृसिंहरूपेण हिरण्यकशिपुः हतः तथा सर्वान् कृत उत्साहः हनिष्यति न च अन्यथा न मे मन्त्रबलं सम्यक् प्रतिभाति यथा हरिं जेतुं यूयं समर्थाः स्त मया त्राता सुरान् अथ तस्मात् कालं प्रतीक्षध्वं कियन्तं दानवोत्तमाः। अहं मध्य महादेवं मन्त्रार्थं प्रव्रजामि वै प्राप्य मन्त्रान् महादेवात् आगमिष्यामि साम्प्रतं युष्मभ्यं तान् प्रदास्यामि यथार्थं दानवोत्तमाः। दैत्या ऊचुः पराजिताः कथं स्थातुं पृथिव्यां मुनिसत्तम शक्ता भवामः अपि अबलाः तावत् कालं प्रतीक्षितुं निहता बलिनः सर्वे केचित् शिष्टाश्च दानवाः न अद्य युक्ताश्च सङ्ग्रामे स्थातुम् एवं सुखावहाः। शक्र उवाच यावदहं मन्त्रविद्याम् आनयिष्यामि शङ्करात् तावद् भवद्भिः स्थातव्यं तपोयुक्तैः शमान्वितैः सामदान आदयः प्रोक्ताः विविद्वद्भिः समयोचिताः। देशं कालं बलं वीरैः ज्ञात्वा शक्तिं बलं बुधैः सेवा अथ समये कार्या शत्रूणां शुभकाम्यया स्वशक्ति उपचये काले हन्तव्याः ते मनीषिभिः तद् अद्य विनयं कृत्वा सामपूर्वं चलेन वै तिष्ठध्वं निकेतेषु मद् आगमनकाङ्क्षया प्राप्य मन्त्रान् महादेवात् आगमिष्यामि दानवाः युध्यामहे पुनः देवान् मान्त्रम् आस्थाय वैबलम् इत्युक्त्वा भृगुः तेभ्यः जगाम कृतनिश्चयः महादेवं महाराज मन्त्रार्थं मुनिसत्तमः। दानवाः प्रेषयामासो प्रह्लादं सुरसन्निधौ सत्यवादिनम् अव्यग्रं सुराणां प्रत्ययप्रदं प्रह्लादस्तु सुरान् प्राह प्रश्रय अवनतः नृपः असुरैः सहितः तत्र वचनं नम्रतायुतं न्यस्तशस्त्राः वयं सर्वे निस्सन्नाहाः तथैव च देवाः तपश्चरिष्यामः संवृताः बल्कलैः युताः। प्रह्लादस्य वचः श्रुत्वा सत्य अभिव्याहृतं तु ततो देवाः न्यवर्तन्त विज्वराः मुदिताश्च ते न्यस्तशस्त्रेषु दैत्येषु विनिवृत्ताः तदा सुराः विश्रब्धाः स्वगृहान् गत्वा क्रीडासक्ताः सुसंस्थिताः। दैत्याः दम्भं समालम्ब्य तापसाः संयुताः कश्यपस्य आश्रमे वासं चक्रुः काव्य आगम इच्छया। काव्यः गत्वा अथ कैलासं महादेवं प्रणम्य च उवाच विपुना पृष्टः किं ते कार्यम् इति प्रभुः मन्त्रान् इच्छामि अहं देव ये न सन्ति बृहस्पतौ पराजाय देवानाम् असुराणां जयाय च। व्यास उवाच तत्श्रुत्वा वचनं तस्य सर्वज्ञः शङ्करः शिवः चिन्तयामास मनसा किं कर्तव्यमतः परं सुरेषु द्रोहबुद्ध्या असौ मन्त्रार्थम् इह साम्प्रतं प्राप्तः काव्यः गुरुः तेषां दैत्यानां विजयाय च रक्षणीया मया देवाः इति सञ्चिन्त्य शङ्करः दुष्करं व्रतम् अत्युग्रं तम् उवाच महेश्वरः पूर्णं वर्षसहस्रं तु कणधूमम् अवाक्षिरः शिराः यदि पास्यसि भद्रं ते ततो मन्त्रान् अवाप्स्यसि इत्युक्तः असौ प्रणम्य येषं बाडम् इति अब्रवीद्वचः व्रतचरामि अहं देव त्वया आज्ञप्तः सुरेश्वर। व्यासोवाच इत्युक्त्वा शङ्करं काव्यः चकार व्रतमुत्तमं दूरपामरतः शान्तः मन्त्रार्थं कृतनिश्चयः। ततो देवाः परिज्ञाय काव्यं व्रतरतं तदा दैत्यान् दम्भरतांश्चैव बभूवुः मन्त्रतत्पराः विचार्य मनसा सर्वे सङ्ग्रामाय उद्यता नृप ययुः धृत आयुधाः तत्र यत्र ते दानवोत्तमाः तान् आगतान् समीक्ष्य अत स आयुधान् दंशितांस्तथा आसंस्ते संविघ्नाः दैत्याः देवान् समन्ततः उत्पेदुः सहसा ते वै सन्नद्धान् भयकर्षिताः अब्रुवन् वचनं तथ्यं ते देवान् बलदर्पितान् यष्टशस्त्रे भयवती आचार्ये व्रतमास्तिते दत्वा अभयं पुरा देवाः सम्प्राप्ताः नख जिगांसया सत्यं वः क्वं गतं देवाः धर्मश्च श्रुतिना उदितः न्यस्तशस्त्राः न हन्तव्याः भीताश्च शरणं गताः
देवा ऊचुः भवद्भिः प्रेषितः काव्यः मन्त्रार्थं कुहकेन च तपो ज्ञातं हि युष्माकं तेन युध्याम एव हि सज्जा भवन्तु युद्धाय सम्रब्धाः शस्त्रपाणयः शत्रुच्छिद्रेण हन्तव्यः एष धर्मः सनातनः। व्यास उवाच तच्छ्रुत्वा वचनं दैत्याः विचार्य च परस्परं पलायनपराः सर्वे निर्गताः भयविह्वलाः शरणं दानवाः जग्मुः भीताः ते काव्यमातरं दृष्ट्वा तान् अतिसन्तप्तान् अभयं च ददौ अत काव्यमाता उवाच न बेतव्यं भयं त्यजत दानवाः मत्सन्निधौ वर्तमानात् न भीः भवितुम् अर्हति। तच्छ्रुत्वा वचनं दैत्याः स्थिताः तत्र गतव्यताः निरायुधाः हि असम्भ्रान्ताः तत्र आश्रमवरे असुराः देवाः तान् विद्रुतान् वीक्ष्य दानवांस्ते पदानुगाः अभिजग्मुः प्रसह्य एतान् अविचार्य बलाबलं तत्र आगताः असुराः सर्वे हन्तुं दैत्यान् समुद्यताः वारिताः काव्यमात्रापि जग्नुः तान् आश्रमस्थितान् हन्यमानान् सुरैः दृष्ट्वा काव्यमाता अतिवेपिता उवाच सर्वान् स निद्रां तपसा वै करोमि अहम् इत्युक्त्वा प्रेरिता निद्रा तान् आगत्य पपात च स इन्द्र निद्रावशं जाताः देवाः मूकवद् अस्थिताः इन्द्रं निद्राजितं दृष्ट्वा दीनं विष्णुः अभाषत मां त्वं प्रविश भद्रं ते नये त्वां च सुरोत्तम एवमुक्तः ततो विष्णुं प्रविवेश पुरन्दरः निर्भयः गतनिद्रश्च बभूव हरिरक्षितः रक्षितं हरिणा दृष्ट्वा शक्रं तत्र गतव्यतं काव्यमाता ततः क्रुद्धा वचनं च इदमब्रवीत् मघवन् त्वां भक्षयामि स विष्णुं वै तपोबलात् पश्यतां सर्वदेवानां ईदृशं मे तपोबलं। व्यास उवाच इत्युक्तौ तु तया देवौ विष्णुः इन्द्रौ योगविद्यया अभिभूतौ महात्मानौ स्तब्धौ तौ सम्बभूवतुः विस्मिताः तु तदा देवाः दृष्ट्वा तौ अतिबाधितौ चक्रुः किल कीलिकिला शब्दं ततस्ते दीनमानसाः क्रोशमानान् सुरान् दृष्ट्वा विष्णुं प्राह शचीपतिः विशेषेण अभिभूतो अस्मि त्वत्तः अहं मधुसूदन जहीयेनां तरसा विष्णु यावत् नौ न दहेत् प्रभो तपसा दर्पितं दुष्टां मा विचारय माधव इत्युक्तः भगवान् विष्णुः शक्रेण प्रथितेन च चक्रं सस्मार तरसा घृणां त्यक्त्वा अथ माधवः स्मृतमात्रं तु सम्प्राप्तं चक्रं विष्णुवशानुगं ददार च करे क्रुद्धः वदार्थं शक्रनोदितः गृहीत्वा तत्करे चक्रं शिरश्चिच्छेदरं सा हतां दृष्ट्वा तु तां शक्रः मुदितश्च अभवत् तथा देवाश्च अतीव सन्तुष्टाः हरिं जय जयेति च तुष्टुवुः मुदिताः सर्वे सञ्जाता विगतज्वराः इन्द्रविष्णु तु सञ्जातौ तत्क्षणात् हृदयव्यथौ स्त्रीवदां शङ्कमानौ तु भृगोः शापं दुरत्ययम् इति श्रीमद्देवी भागवते महापुराणे अष्टादशसाहस्र्यां संहितायां चतुर्थस्कन्धे शक्रमातुः वधवर्णनं नाम एकादशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ द्वादशोऽध्यायः। व्यास उवाच तं दृष्ट्वा तु वदं घोरं चुक्रोध भगवान् भृगुः वेपमानः अधिदुःखार्थः प्रोवाच मधुसूदनं भृगुरुवाच अकृत्यं ते कृतं विष्णो जानन् पापं महामते वदो अयं विप्रजातायाः मनसा कर्तुम् अक्षमः आख्यातः त्वं सत्त्वगुणः स्मृतः ब्रह्मा च राजसः तथा असौ तामसः शम्भुः विपरीतं कथं स्मृतं तामसस्त्वं कथं जातः कृतं कर्म अतिनिन्दितम् अवध्या स्त्री त्वया विष्णो हता कस्मात् निरागसा शापामि त्वां दुराचारं किम् अन्यत् प्रकरोमि ते विदुरो अहं कृतः पापः त्वया अहं शक्रकारणात् न शपे अहं तथा शक्रं शपे त्वां मधुसूदन सदा छलपरो असि त्वं कीटयोनिः दुराशयः ये च त्वं प्राहुः ते सात्विकं प्राहुः ते मूर्खाः मुनयः किल तामसः त्वं दुराचारः प्रत्यक्षं मे जनार्दन अवतारा मृत्युर्लोके सन्तो मत् शापसम्भवाः प्रायः गर्भभवं दुःखं भुङ्क्ष्व पापात् जनार्दन। व्यास उवाच ततः तेन अथ शापेन नष्टे धर्मे पुनः पुनः लोकस्य च हितार्थाय जायते मानुषेषु इह। राजोवाच भृगुभार्या हता तत्र चक्रे
पुत्रेण अमिततेजसा गार्हस्थ्यं च पुनः तस्य कथं जातं महात्मनः। व्यास उवाच इति शप्त्वा हरिं रोषात् आधाय शिरः त्वरन् काये संयोज्य तरसा भृगुः प्रोवाच कार्यवित् अद्य त्वां विष्णुना देवी हतां सञ्जीवयामि अहं यदि कृष्णः मया धर्मः ज्ञायते चरितो अपि वा तेन सत्येन जीवेत यदि सत्यं ब्रवीमि अहं पश्यन्तु देवताः सर्वाः मम तेजोबलं महत् अद्भिः त्वां प्रोक्ष्य शीताभिः जीवयामि तपोबला सत्यं शौचं तथा वेदाः यदि मे तपसः बलं। व्यास उवाच अद्भिः सम्प्रोक्षिता देवी सद्यः सञ्जीविता तदा उत्थिता परमप्रीता भृगोः भार्या शुचिस्मिता ततस्तां सर्वभूतानि दृष्ट्वा सुप्त उत्थिताम् इव साधुसादीति तं तां तु तुष्टुभुः सर्वतो दिशम् एवं सञ्जीविता तेन भृगुणा वरवर्णिने विस्मयं परमं जग्मुः देवाः स इन्द्राः विलोक्य तत् इन्द्रः सुरनाथः अत उवाच मुनिना जीविता सती काव्यः तप्त्वा तपो घोरं किं करिष्यति मन्त्रवित्। व्यास उवाच गता निद्रा सुरेन्द्रस्य देहे क्षेमम् अभूत् नृप स्मृत्वा काव्यस्य वृत्तान्तं मन्त्रार्थम् अतिदारुणं विमृश्य मनसा शक्रः जयन्तीं स्वसुतां तदा उवाच कन्यां चारु अङ्गीं स्मितपूर्वम् इदं वचः गच्छ पुत्री मया दत्ता काव्याय त्वं तपस्विने समाराधय तन्वङ्गी मत्कृते तं वशं कुरु उपचारैः मुनिं तैस्तैः समाराध्य मनप्रियैः वयं ते तरसा गत्वा हर तत्र वराश्रमे। सा पितुः वचनं श्रुत्वा तत्र आगच्छन् मनोरमा तम् अपश्यत् विशालाक्षी पिबन्तं धूमम् आश्रमे तस्य देहं समालोक्य स्मृत्वा वाक्यं पितुः तदा कदलीदलम् आदाय बीजयामास तं मुनिं निर्मलं शीतलं वारि समानीय सुवासितं पानाय कल्पयामास भक्त्या परमया लघु छायां वस्त्र आतपत्रेण भास्करे मध्यगे सति रचयामास तन्वङ्गी स्वयं धर्मे स्थिता सति फलानि आनीय दिव्यानि पक्वानि मधुराणि च मुमोच अग्रे मुनेः तस्य भक्षार्थं विहितानि च कुशाः प्रादेशमात्रा हि हरिताः शुकसन्निभाः ददार अग्रे अथ पुष्पाणि नित्यकर्म समृद्धये निद्रार्थं कल्पयामास संस्तरं पल्लवान्वितं तस्मिन् मुनौ च आदरस्था चकार व्यजनं शनैः हावभावादिकं किञ्चित् विकारजननं च तत् न चकार जयन्ती सा शापभीता मुनेः तदा स्तुतिं चकार तन्वङ्गी गीर्भिः तस्य महात्मनः सुभाषिणी अनुकूलाभिः प्रीतिकर्तृभिः अपि उत प्रबुद्धे जलमादाय ददार आचमनाय च मनो अनुकूलं सततं कुर्वन्ति व्यचरत् तदा इन्द्रो अपि सेवकांस्तत्र प्रेषयामास चातुरः प्रवृत्तिं ज्ञातकामो वै मुनेः तस्य जितात्मनः एवं बहूनि वर्षाणि परिचर्यपरा अभवत् निर्विकारा जितक्रोधा ब्रह्मचर्यपरा सति पूर्णे वर्षसहस्रे तु परितुष्टः महेश्वरः वरेण चन्दयामास काव्यं प्रीतमनाहरः ईश्वर उवाच यच्च किञ्चिदपि ब्रह्मन् विद्यते भृगुनन्दन प्रतिपश्यसि यत्सर्वं यच्च वाक्यं न कस्यचित् सर्व अभिभावकत्वेन भविष्यसि न संशयः अवध्यः सर्वभूतानां प्रजा ईशश्च द्विजोत्तमः। व्यास उवाच एवं दत्त्वा वरान् शम्भुः तत्र एव अन्तरदीयत काव्यः ताम् अथ संवीक्ष्य जयन्तीं वाक्यमब्रवीत् कासि कस्यासि शिष्योणि ब्रूहि किं ते चिकीर्षितं किमर्थं इह सम्प्राप्ता कार्यं वद वरोरुमे किं वाञ्छसि करोमि अद्य दुष्करं चेत् सुलोचने प्रीतो अस्मि त्वत्कृतेन अद्य वरं वरय सुवृते। ततः सा तु मुनिं प्राह जयन्ती मुदितानना चिकीर्षितं मे भगवन् तपसा ज्ञातुम् अर्हसि। शुक्र उवाच ज्ञातं मया तथापि त्वं ब्रूहि यन्मनसा ईप्सितं करोमि सर्वथा भद्रं प्रीतो अस्मि परिचर्यया। जयन्ती उवाच शक्रस्य अहं सुता ब्रह्मन् पित्रा तुभ्यं समर्पिता जयन्ती नामतः च अहं जयन्त अवरजा मुने स काम अस्मि त्वयि विभो वाञ्छितं कुरु मे अधुना रंस्ये त्वया महाभाग धर्मतः प्रीतिपूर्वकं। शुक्र उवाच मया सह त्वं शुश्रोणि 10 वर्षाणि भामिनि सर्वैः भूतैः अदृश्या च रमस्व इह यदृच्छया। व्यास उवाच एवमुक्त्वा गृहं गत्वा जयन्त्याः पाणिमुद्वहन् तया सह अवसेत्
अवसत् देव्या 10 वर्षाणि भार्गवः अदृश्यः सर्वभूतानां मायया संवृतः प्रभुः दैत्याः तमागतं श्रुत्वा कृतार्थं मन्त्रसंयुतम् अभिजग्मुः गृहे तस्य मुदिताः ते दिदृक्षवः न अपश्यन् रममाणं ते जयन्त्या सह संयुतं तदा विमनसः सर्वे जाताः भग्न उद्यमाश्चते परा अतिदीनाश्च वीक्षमाणाः पुनः पुनः दृष्ट्वा तं तु संवृत्तं प्रतिजग्मुः यथागतं स्वगृहान् दैत्यवर्याः ते चिन्ताविष्टाः भयातुराः रममाणं तथा ज्ञात्वा शक्रः प्रोवाच तं गुरुं बृहस्पतिं महाभागं किं कर्तव्यम् इतः परं गच्छ अद्य दानवान् ब्रह्मन् मायया त्वं प्रलोभय अस्माकं कुरु कार्यं त्वं बुद्धिया सञ्चिन्त्यमानः तच्छ्रुत्वा वचनं काव्यं रममाणं सुसंवृतं ज्ञात्वा तद्रूपमास्ताय दैत्यान् प्रति ययौ गुरुः गत्वा तत्र अतिभक्त्या असौ दानवान् समुपाह्वयत् आगताः ते असुराः सर्वे ददृशुः काव्यमग्रतः प्रणम्य संसिताः सर्वे काव्यं मत्वा अतिमोहिताः न विदुः ते गुरोः मायां काव्यरूपविभाविनीं तानुवाच गुरुः काव्यरूपः प्रच्छन्नमायया स्वागतं मम याज्यानां प्राप्तो अहं वः हिताय वै अहं वः बोधयिष्यामि विद्यां प्राप्ताम् अमायया तपसा तोषितः शम्भुः युष्मत् कल्याणहेतवे तच्छ्रुत्वा प्रीतमनसः जाताः ते दानवोत्तमाः कृतकार्यं गुरुं मत्वा जहृषुः ते विमोहिताः प्रणेमुः ते मुदा युक्ताः निरातङ्गाः गतव्यताः देवेभ्यश्च भयं त्यक्त्वा तस्तुः सर्वे निरामयाः इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां चतुर्थस्कन्धे जयन्त्या शुक्रसहवासवर्णनं नाम 12ोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ 13ओऽध्यायः। राजोवाच किं कृतं गुरुणा पश्चात् भृगुरूपेण वर्तत चलेन एव हि दैत्यानां पौरोहित्येन धीमता गुरुः सुराणाम् अनिशं सर्वविद्यानिधिः तदा सुतो अङ्गिरसः एव असौ स कथं चलकृत् मुनिः धर्मशास्त्रेषु सर्वेषु सत्यं धर्मस्य कारणं कथितं मुनिभिः येन परमात्मा अपि लभ्यते वाचस्पतिः तथा मिथ्यावक्ता चेत् दानवान् प्रति कः सत्यवक्ता संसारे भविष्यति गृहाश्रमे आहारात् अधिकं भोज्यं ब्रह्माण्डविभवेनपि न तदर्थं मुनयः मिथ्या प्रवर्तन्ते कथं मुने शब्दप्रमाणमुच्छेदं शिष्ट अभावे गतं न किं चलकर्म प्रवृत्ते वा विगीतत्वं गुरौ कथम् देवाः समुद्भूताः राजसा मानवाः स्मृताः तिर्यं च तामसाः प्रोक्ताः उत्पत्तौ मुनिभिः किल अमराणां गुरुः साक्षात् मिथ्यावादी स्वयं यदि तदा कः सत्यवक्ता स्यात् राजसः तामसः पुनः क्वा स्थितिः तस्य धर्मस्य सन्देहो अयं मम आत्मनः का गतिः सर्वजन्तूनां मिथ्याभूते जगत्त्रये हरिः ब्रह्मा शचीकान्तः तथा अन्ये सुरसत्तमाः सर्वे चलविद्यौ दक्ष मनुष्याणां च काकथा कामक्रोध अभिसन्तप्ताः लोभ उपहतचेतसः छले दक्षाः सुराः सर्वे मुनयश्च तपोधनाः वसिष्ठः वामदेवश्च विश्वामित्रः गुरुः तथा ये ते पापरताः का अत्र गतिः धर्मस्य मानदः इन्द्रः अग्निः चन्द्रमा वेदाः परदार अभिलम्पटाः आर्यत्वं भुवनेषु येषु स्थितं कुत्र मुने वद वचनं कस्य मन्तव्यम् उपदेश धिया अनग सर्वे लोभ अभिभूताः ते देवाः मुनेः तदा व्यासोवाच किं विष्णुः किं शिवः ब्रह्मा मघवा किं बृहस्पतिः देहवान् प्रभवति एव विकारैः संयुतः तथा रागी विष्णुः शिवो रागी ब्रह्मापि रागसंयुतः रागवान् किम् अकृत्यं वै न करोति नराधिप रागवानपि चातुर्यात् विदेह इव लक्ष्यते सम्प्राप्ते सङ्कटेषु अपि गुणैः सम्पाद्यते किल कारणात् रहितं कार्यं कथं भवितुमर्हति ब्रह्मादीनां च सर्वेषां गुणा एव हि कारणं 25 समुद्भूताः देहाः तेषां न च अन्यथा काले मरणधर्माः ते सन्देहः कः
अत्र ते नृप पर उपदेशे विस्पष्टं शिष्टाः सर्वे भवन्ति च। विप्लुतिः हि अवशेषेण स्वकार्ये उपस्थिते कामः क्रोधः तथा लोभद्रोह अहङ्कार मत्सराः देहवान् कः परित्यक्तुम् ईशः भवति तान् पुनः संसारो अयं महाराज सदा एवं विधः स्मृतः न अन्यथा प्रभवति एव शुभ अशुभमयः किल कदाचित् भगवान् विष्णुः तपश्चरति दारुणं कदाचित् विविधान् यज्ञान् वितनोति सुराधिपः कदाचित् तु रमा रङ्गरञ्जितः परमेश्वरः रमते किल वैकुण्ठे तद्वशः तरुणः विभुः कदाचित् दानवैः सार्धं युद्धं परमदारुणं करोति करुणासिन्धुः तद्बाण आपीडितः वृषं कदाचित् जयम् आप्नोति दैवात् स अपि पराजयं सुख दुःख अभिभूतो असौ भवति एव न संशयः शेते कदाचित् वै योगनिद्रा समावृतः काले जागर्ति विश्वात्मा स्वभाव प्रतिबोधितः शर्वा ब्रह्मा हरिश्च इति इन्द्राद्या ये सुराः तथा मुनयश्च विनिर्माणैः स्व आयुषः विचरन्ति निशा अवसाने सञ्जाते जगत्स्थावरजङ्गमं म्रियतेन अत्र सन्देहः नृप किञ्चित् कदापि च स्व आयुषः अन्ते पद्मजाद्याः क्षयं रुच्छन्ति पार्थिव प्रभवन्ति पुनः विष्णुहर शक्र आदयः सुराः तस्मात् कामादिकान् भावान् देहवान् प्रतिपद्यते न अत्र ते विस्मयः कार्यः कदाचिदपि पार्थिव संसारो अयं तु सन्दिग्धः कामक्रोधादिभिः नृप दुर्लभः तद् विनिर्मुक्तः पुरुषः परमार्थवित् यो बिभेति इह संसारे स धारा न करोति अपि विमुक्तः सर्वसङ्गेभ्यः विचरति अविशङ्कितः तस्मात् बृहस्पतेः भार्या शशिना लम्बिता पुनः गुरुणा लम्बिता भार्या तथा भ्रातुः यवीयसः एवं संसारचक्रे अस्मिन् लोभादिभिः वृथा गार्हस्थ्यं च सम आस्ताय कथं मुक्तः भवेन्नरः तस्मात् सर्वप्रयत्नेन हित्वा संसारसारताम् आराधयेत् महा ईशानीं सच्चिदानन्दरूपिणीं तन्माया गुणतः छन्नं जगत् एतत् चराचरं भ्रमति उन्मत्तवत् सर्वं मदिरा मत्तवत् नृप तस्या आराधनेन एव गुणान् सर्वान् विमृद्य च मुक्तिं भजेत मतिमान् न अन्यः पन्थास्तु इतः परः आराधिता महेशानि न यावत् कुरुते कृपां तावत् भवेत् सुखं कस्मात् कः अन्यः अस्ति दयया युतः करुणासागरमेतां भजेत् तस्मात् अमायया यस्याः तु भजनेन एव जीवन्मुक्तत्वम् अश्नुते मानुष्यं दुर्लभं प्राप्य सेविता न महेश्वरी निःश्रेणिक अग्रात्पतिता अधः इत्येव विद्महे अहङ्कार आवृतं विश्वं गुणत्रय समन्वितम् असत्येन अपि सम्बद्धं मुच्यते कथमन्यथा कित्वा सर्वं ततः सर्वैः संसेव्या भुवनेश्वरी राजोवाच किं कृतं गुरुणा तत्र काव्यरूपधरेण च कदा शुक्रः समायातः तन्मे ब्रूहि पितामहः व्यासोवाच शृणु राजन् प्रवक्ष्यामि यत्कृतं गुरुणा तदा कृत्वा काव्यस्वरूपं च प्रच्छन्नेन महात्मना गुरुणा बोधिताः दैत्याः मत्वा काव्यं स्वकं गुरुं विश्वासं परमं कृत्वा बभूवुः तन्मयाः तदा विद्यार्थं शरणं प्राप्ताः भृगुं मत्वा अतिमोहिताः गुरुणा विप्रलब्धाः ते लोभात् कः वा न मुह्यति 10 वर्षात्मके काले सम्पूर्णसमये तदा जयन्त्या सह क्रीडित्वा काव्यः याज्यान् अचिन्तयन् आशयामम मार्गन्ते पश्यन्तः संस्थिताः किल गत्वा तान् वै प्रपश्ये अहं याज्यान् अतिभयातुरान् मा देवेभ्यः भयं तेषां मद्भक्तानां भवेदिति सञ्चिन्त्य बुद्धिमास्ताय जयन्तीं प्रत्युवाचः देवान् एव उपसंयान्ति पुत्राः मे सा चारुलोचने
समयः ते अद्य सम्पूर्णः जातो अयं दशवार्षिकः तस्मात् गच्छामि अहं देवी द्रष्टुं याज्यान् सुमध्यमे पुनरेव आगमिष्यामि तव अन्तिकम् अनुद्रुतः तथा इति तम् उवाच अथ जयन्ती धर्मवित्तमा यथा इष्टं गच्छ धर्मज्ञ न ते धर्मं विलोपये तच्छ्रुत्वा वचनं काव्यः जगाम त्वरितः ततः अपश्यद्दानवानां च पार्श्वे वाचस्पतिं तदा छद्मरूपधरं सौम्यं बोधयन्तं चलेन तान् जैनं धर्मं कृतं स्वेन यज्ञनिन्दापरं तदा भो देवरिपवः सत्यं ब्रवीमि भवतां हितम् अहिंसा परमः धर्मः अहन्तव्या हि आततायिनः द्विजैः भोगरतैः वेदे दर्शितं हिंसनं पशोः जिह्वा आस्वादपरैः कामम् अहिंसा एव परामता एवं विधानि वाक्यानि वेदशास्त्र अपराणि च ब्रुवाणं गुरुम् आकर्ण्य विस्मितः असौ भृगोः सुतः चिन्तयामास मनसा मम द्वेष्यः गुरुः किल वञ्चिताः किल धूर्तेन याज्यामे न अत्र संशयः दिग् लोभं पापजीय बीजं वै नरकद्वारम् ऊर्जितं गुरुः अपि अनृतं ब्रूते प्रेरितः येन पाप्मना प्रमाणं वचनं यस्य सः अपि पाखण्डधारकः गुरुः सुराणां सर्वेषां धर्मशास्त्रप्रवर्तकः किं न लभते लोभात् मलिनीकृतमानसः अन्यः अपि गुरुरपि एवं जातः पाखण्डपण्डितः शैलूषचेष्टितं सर्वं परिगृह्य द्विजोत्तमः वञ्चयति अतिसम्मूढान् दैत्यान् याज्यान् ममापि असौ इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां चतुर्थस्कन्धे शुक्ररूपेण गुरुणा दैत्यवञ्चनावर्णनं नाम त्रयोदशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ चतुर्दशोऽध्यायः। व्यास उवाच इति सञ्चिन्त्य मनसा तान् उवाच हसन्निव वञ्चिता मत्स्वरूपेण दैत्याः किं गुरुणा किल अहं काव्यः गुरुश्च अयं देवकार्यप्रसादकः अनेन वञ्चिता यूयं मद्याज्याः न अत्र संशयः मा श्रद्धध्वं वचो अस्य आर्याः दाम्बिकः अयं मद आकृतिः अनुगच्छत मां याज्याः त्यजत येनं बृहस्पतिम् इति आकर्ण्य वचः तस्य दृष्ट्वा तौ सदृशौ पुनः विस्मयं परमं जग्मुः काव्यः अयमिति निश्चिताः स तान् वीक्ष्य सुसम्भ्रान्तान् गुरुः वाक्यम् उवाचः गुरुः वः वञ्चयति एव मद्रूपो अयं बृहस्पतिः प्राप्तः वञ्चयितुं युष्मान् देवकार्यार्थसिद्धये मा विश्वासं वचः तस्य कुरुध्वं दैत्यसत्तमाः प्राप्ता विद्या मया शम्भोः युष्मान् अध्यापयामि तां देवेभ्यः विजयं नूनं करिष्यामि न संशयः इति श्रुत्वा गुरोः वाक्यं काव्यरूपधरस्य ते विश्वासं परमं जग्मुः काव्यो अयमिति निश्चयात् काव्येन बहुधा तत्र बोधिताः किल दानवाः बुबुधुः न गुरोः माया मोहिताः कालपर्ययात् एवं ते निश्चयं कृत्वा ततो भार्गवम् अब्रुवन् अयं गुरुः नः धर्मात्मा बुद्धिदश्च हिते रतः दशवर्षाणि सततम् अयं नः शास्त्री भार्गवः गच्छत्वं कुहकभासी नः न अस्माकं गुरुः अपि उत इत्युक्त्वा भार्गवं मूढाः निर्भर्त्स्य च पुनः जगृहुः तं गुरुं प्रीत्या प्रणिपत्य अभिवाद्य च काव्यस्तु तन्मयान् दृष्ट्वा चुकोप अत शशापः दैत्यान् विबोधितान् मत्वा गुरुणा च अतिवञ्चितान् यस्मात् मया बोधिताः वै गृह्णीयुः न च मे वचः तस्मात् प्रणष्टसंज्ञाः वै पराभवम् अवाप्स्यत मद् अवज्ञाफलं कामं स्वल्पे काले हि अवाप्स्यत तदा अस्य कपटं सर्वं परिज्ञातं भविष्यति। व्यास उवाच इत्युक्त्वा असौ जगाम आशु भार्गवः क्रोधसंयुतः बृहस्पतिः मुदं प्राप्य तस्थौ तत्र समाहितः ततः शप्तान् गुरुः ज्ञात्वा दैत्यान् तान् भार्गवेण हि जगाम तरसा त्यक्त्वा स्वरूपं स्वं विधाय च गत्वा उवाच तदा शक्रं कृतं कार्यं मया ध्रुवं शप्ताः शुक्रेण ते दैत्याः मया त्यक्ताः पुनः किल निराधाराः कृता नूनं यतद्वं सुरसत्तमाः सङ्ग्रामार्थं महाभाग शापदग्धाः मया कृताः इति श्रुत्वा गुरोः वाक्यं मघवा मुदम् आप्तवान् जहृषुश्च सुराः सर्वे प्रतिपूज्य बृहस्पतिम्
सङ्ग्रामाय मतिं चक्रुः संविचार्य मितः पुनः निर्ययुः मिलिताः सर्वे दानव अभिमुखाः सुराः सुरान् सुमद्यतान् ज्ञात्वा सुरान् समुद्यतान् ज्ञात्वा कृत उद्योगान् महाबलान् अन्तर्हितं गुरुं चैव बभूवुः चिन्तया अन्विताः परस्परम् अथ ऊचुस्ते मोहिताः तस्य मायया सम्प्रसाद्य महात्मा च यातः असौ रुष्टमानसः वञ्चयित्वा गतः पापः गुरुकपटपण्डितः भ्रातृस्त्रीलम्बनः प्रायः मलिनः अन्तर्बहिः शुचः किं कुर्मः क्व च गच्छामः कथं काव्यं प्रकोपितं कुर्वीमहि सहायार्थं प्रसन्नं हृष्टमानसम् इति सञ्चिन्त्य ते सर्वे मिलिताः भयकम्पिताः प्रह्लादं पुरतः कृत्वा जग्मुः ते भार्गवं पुनः प्रणेमुश्च चरणौ तस्य मुनेः मौनभृतः तदा भार्गवः तानुवाच अथ रोषसंरक्तलोचनः मया प्रबोधिताः यूयं मोहिताः गुरुमायया न गृहीतं वचो योग्यं तदा याज्याः हितं शुचि तदा अवगणितश्च अहं भवद्भिः तद्वशं गतैः प्राप्तं नूनं मद उन्मत्तैः मम अवमानजं फलं तत्र गच्छत सद्भ्रष्टाः यत्र असौ कपटाकृतिः वञ्चकः सुरकार्यार्थी न अहं तद्विद्धि वञ्चकः व्यास उवाच एवं ब्रुवन्तं शुक्रन्तो वाक्यसन्दिग्धया गिरा प्रह्लादः तं तदा उवाच गृहीत्वा चरणौ ततः प्रह्लाद उवाच भार्गव अद्य सम् आयातान् याज्यान् अस्मान् तथा आतुरान् त्यक्तुं न अर्हसि सर्वज्ञ त्वद्हितान् तनयान् हि नः गते त्वयि तु मन्त्रार्थं शैलूषेण दुरात्मना त्वद्वेषमधुर आलापैः वयं तेन प्रवञ्चिताः ज्ञानकृतदोषेण नैव कुप्यते शान्तिमान् सर्वज्ञः त्वं विजानासि चित्तं नः प्रवणं त्वयि ज्ञात्वा नः तपसा भावं त्यज कोपं महामते ब्रुवन्ति मुनेः सर्वे क्षणकोपाः हि साधवः जलं स्वभावतः शीतं वन्य आतप समागमात् भवति उष्णं वियोगात् च शीतत्वम् अनुगच्छति क्रोधः चाण्डालरूपः वै त्यक्तव्यः सर्वदा बुधैः तस्माद् रोषं परित्यज्य प्रसादं कुरु सुव्रत यदि न त्यजसि क्रोधं त्यजसि अस्मान् सुदुःखितान् त्वया त्यक्ताः महाभाग गमिष्यामः रसातलं व्यास उवाच प्रह्लादस्य वचः श्रुत्वा भार्गवः ज्ञानचक्षुषा विलोक्य सुमना भूत्वा तान् उवाच हसन्निव न भेतव्यं न गन्तव्यं दानवाः वा रसातलं रक्षयिष्यामि वः याज्यान् मन्त्रैः आविततैः किल हितं सत्यं ब्रवीमि अद्य शृणुध्वं तत्तु निश्चयं वचनं मम जर्मज्ञाः श्रुतं यद् ब्रह्मणः पुरा अवश्यं भाविनः भावाः प्रभवन्ति शुभ अशुभाः दैवं न च अन्यथा कर्तुं क्षमः कोऽपि धरातले अद्य मन्दबलाः यूयं कालयोगात् असंशयं दैवैः जिताः सकृत् शापि पातालं प्रतिपत्स्यत प्राप्तः पर्यायकालः वः इति ब्रह्मा अभ्यभाषत भुक्तं राज्यं भवद्भिः च पूर्णं सर्वं समृद्धिमत् युगानि दशपूर्णानि देवान् आक्रम्य मूर्धनि देवयोगाच्च युष्माभिः भुक्तं त्रैलोक्यमूर्जितं सावर्णिके मनौ राज्यं पुनः तत्तु भविष्यति पौत्रः त्रैलोक्यविजयी राज्यं प्राप्स्यति ते बलिः यदा वामनरूपेण कृतं देवेन विष्णुना तदा एव च भवत् पौत्रः प्रोक्तः देवेन जिष्णुना कृतं येन बले राज्यं देव वाञ्छार्थसिद्धये त्वम् इन्द्रः भविता च अग्रे स्थिते सावर्णिके मनौ भार्गव उवाच इत्युक्तः हरिणा पौत्रः तव प्रह्लाद साम्प्रतम् अदृश्यः सर्वभूतानां गुप्तश्चरति भीतवत् एकदा वासवेन असौ बलिः
गर्दभरूपवाक् शून्ये गृहे स्थितः कामं भयभीतः शतक्रतोः पृष्टश्च बहुधा तेन वासवेन बलिः तदा किमर्थं गार्दभं रूपं कृतवान् दैत्यपुङ्गव भोक्ता स्वं सर्वलोकस्य दैत्यानां च प्रशासिता न लज्जाकररूपेण तव राक्षससत्तम तस्य तद्वचनं श्रुत्वा दैत्यराजः बलिः तदा प्रोवाच वचनं शक्रं को अत्र शोकः शतक्रतो यथा विष्णुः महातेजाः मत्स्य कच्छपगतां गतः तथा अहंकाररूपेण संस्थितः कालयोगतः यथा त्वं कमले लीनः संस्थितः ब्रह्महत्यया पीडितश्च तथा हि अद्य स्थितो अहंकाररूपदृक् दैव अधीनस्य किं दुःखं किं सुखं पाकशासन कालः करोति वै नूनं यदिच्छसि यथा तथा भार्गवोवाच इति तौ बलिदेवेशौ कृत्वा संविदम् उत्तमां प्रबोधं प्रापतुः कामं यथास्थानं च जग्मतुः इति एतत्ते सम् आख्याताः मया बलिष्ठता दैवाधीनं जगत्सर्वं सदा एव असुरमानुषम् इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां चतुर्थस्कन्धे प्रह्लादेन शुक्रकोपसान्त्वनं नाम चतुर्दशोऽध्यायः सर्वं जगदम्बार्पणमस्तु। अथ पञ्चदशोऽध्यायः व्यास उवाच इति तस्य वचः श्रुत्वा भार्गवस्य महात्मनः प्रह्लादस्तु सुसंहृष्टः बभूव नृपनन्दनः ज्ञात्वा दैवं बलिष्ठं च प्रह्लादः तानुवाचः कृते अपि युद्धेन जयः भविष्यति कदाचन तदा ते जैनः प्रोचको दानवाः मदगर्विताः सङ्ग्रामः तु प्रकर्तव्यः दैवं किं न विदामहे निरुद्यमानां दैवं हि प्रधानम् असुराधिप केन दृष्टं क्व वा दृष्टं कीदृशं केन निर्मितं तस्माद् युद्धं करिष्यामः बलमास्ताय साम्प्रतं भव अग्रे दैत्यवर्य त्वं सर्वज्ञोऽसि महामते इत्युक्तः तैः तदा राजन् प्रह्लादः प्रबल अरिहा सेनानीश्च तदा भूत्वा देवान् युद्धे समाहूयत् ते अपि तत्र असुरान् दृष्ट्वा सङ्ग्रामे समुपस्थितान् सर्वे संवृतसम्भाराः देवाः तान् सम् अयोधयन् सङ्ग्रामस्तु तदा घोरः शक्रप्रह्लादयोः अभूत् पूर्णं वर्षशतं तत्र मुनीनां विस्मयावहः वर्तमाने महायुद्धे शुक्रेण प्रतिपालिताः जयमापुः तदा दैत्याः प्रह्लादप्रमुखाः नृप तदा एव इन्द्रः गुरोः वाक्यात् सर्वदुःखविनाशिनीं संस्मार मनसा देवी मुक्तिदां परमां शिवाम् इन्द्र उवाच जय देवी महामाये शूलधारिणी च अम्बिके शङ्खचक्रगदा पद्म खड्गहस्ते अभयप्रदे नमस्ते भुवन ईशानी शक्ति दर्शननायिके दशतत्त्वात्मिके मातः महाबिन्दुस्वरूपिणी महाकुण्डलिनी रूपे सच्चिदानन्दरूपिणी प्राण अग्निहोत्रविद्ये न ते नमो दीपशिखात्मिके पंचकोश अंतर्गते पुच्छब्रह्मस्वरूपिणी आनन्दकलिके मातः सर्व उपनिषद अर्चिते मातः प्रसीद सुमुखे भवहीन सत्त्वां त्रायस्वनः जननी दैत्यपराजितान् वै त्वं देवी नः शरणदा भुवने प्रमाणा शक्तासि दुःखशमने अखिलवीर्ययुक्ते ध्यायन्ति ये अपि सुखिनः नितरां भवन्ति दुःख अन्विता विगतशोकभयाः तथा अन्ये मोक्षार्थिनः विगत मान विमुक्तसङ्गाः संसारवारिधिजलं प्रतरन्ति संसन्तः त्वं देवी विश्वजननी प्रतितप्रभावः संरक्षणार्थमुदित आर्तिहर प्रतापा संहर्तुमेतदखिलं किल कालरूपा को वेति ते अम्बचरितं ननु मन्दबुद्धिः ब्रह्महरश्च हरिदश्वरतः हरिश्च इन्द्रः यमः वरुण अग्निसमीरणौ च ज्ञातुं क्षमा न मुनयो अपि महानुभावा यस्याः प्रभावमतुलं निगम आगमाश्च धन्यास्ते एव तव भक्तिपरा महान्तः संसारदुःखरहिताः सुखसिन्धुमग्नाः ये भक्तिभावरहिताः न कदापि दुःख अम्बोधिं जनिक्षयतरङ्गम् उमे तरन्ति ये विद्यमानाः सितचामरैश्च क्रीडन्ति धन्याः शिबिकादिरूढाः तैः पूजिता त्वं किल पूर्वदेहे नाना उपहारैः इति चिन्तयामि ये पूज्यमानाः वरवारणास्ताः विलासिनी वृन्दविलासयुक्ताः सामान्तकैः च
उपनतैः व्रजन्ति मन्ये हि तैः त्वं किल पूजितासि। एवं व्यासोवाच एवं सुधा भगवता देवी विश्वेश्वरी तदा प्रादुर्बभूव तरसा सिंहारूढा चतुर्भुजा शङ्खचक्रगदा पद्मान् बिभ्रति चारुलोचना रक्ताम्बरधरा देवी दिव्यमाल्या विभूषणा। तानुवाच सुरान् देवी प्रसन्नवदना गिरा भयं त्यजन्तु भो देवाः शं विधास्ये किल अधुना। इत्युक्त्वा सा तदा देवी सिंहारूढा अतिसुन्दरी जगामतरसा तत्र यत्र दैत्या मदान्विताः प्रह्लादप्रमुखाः सर्वे दृष्ट्वा देवीं पुरस्थिताम् ऊचुको परस्परं भीताः किं कर्तव्यमितः। तदा देवं नारायणं च अत्र सम्प्राप्ता चण्डिका किल महिषा अन्तकरी नूनं चण्डमुण्डविनाशिनी निगनिष्यति नः सर्वान् अम्बिका न अत्र संशयः। वृकदृष्ट्या यया पूर्वं निहतौ मधुकैडभौ वक्रदृष्ट्या यया पूर्वं निहतौ मधुकैडभौ एवं चिन्तातुरान् वीक्ष्य प्रह्लादः तानुवाचः योद्धव्यं न अथ गन्तव्यं पलाय्य दानवोत्तमाः। नमुचिकेतानुवाच अथ पलायनपरान् इह हनिष्यति जगन्माता ऋषिता किल हेतिभिः। तथा कुरु महाभाग यथा दुःखं न जायते व्रजामः अद्य एव पातालं स्तां तुद्वा तद् अनुज्ञया। प्रह्लाद उवाच स्तौमि देवी महामायां सृष्टिस्थिति अन्तकारिणीं सर्वेषां जननीं शक्तिं भक्तानाम् अभयं करीं। व्यास उवाच इत्युक्त्वा विष्णुभक्तः तु प्रह्लादः परमार्थवित् तुष्टाव जगदां दात्रीं कृत अञ्जलिपुटः तदा माला सर्पवत् आभाति यस्यां सर्वं चराचरं सर्व अधिष्ठानरूपायै तस्यै ह्रीं मूर्तये नमः। त्वत्तः सर्वमिदं विश्वं स्थावरं जङ्गमं तदा अन्ये निमित्तमात्राः ते कर्तारः तव निर्मिताः। नमो देवी महामाये सर्वेषां जननी स्मृता को भेदः तव देवेषु दैत्येषु स्वकृतेषु च मातुः पुत्रेषु को भेदः अपि अशुभेषु शुभेषु च। तथा एव देवेषु अस्मासु न कर्तव्यः त्वया अधुना यादृशाः तादृशाः मातः सुताः ते दानवाः किल यतः त्वं विश्वजननी पुराणेषु प्रकीर्तिता ते अपि स्वार्थपराः नूनं यथा एव वयमपि उत न अन्तरं दैत्यसुरयोगो भेदो अयं मोहसम्भवः दारादिभोगेषु वयं सक्ताः दिवानिशं तथैव देवाः देवेशी को भेदः असुरदेवयोः ते अपि कश्यपदायादाः वयं तत्सम्भवाः किल कुतः विरोधसम्भूतिः जाता मातः तव अधुना न तथा विहितं मातः त्वयि सर्वसमुद्भवे साम्यथा एव त्वया स्थाप्य देवेषु अस्मासु चैव हि गुणव्यतिकरात् सर्वे समुत्पन्नाः सुर असुराः गुणान्विताः भवेयुः ते कथं देहभृतो अमराः कामक्रोधश्च लोभश्च सर्वदेहे संस्थिताः वर्तन्ते सर्वदा तस्मात् कः अविरोधी भवेज्जनः त्वया मितः विरोधो अयं कल्पितः किल कौतुकात् मन्यामहे विभेदेन नूनं युद्धदिदृक्षया अन्यथा खलु भ्रातॄणां विरोधः कीदृशे अनगे त्वं चेत् न इच्छसि चामुण्डे वीक्षितुं कलहं किल जानामि धर्मज्ञे वेद्मि च अहं शतक्रतुं तथापि कलहः अस्माकं भोगार्थं देवी सर्वदा एकः कोऽपि न शास्ता अस्ति संसारे त्वां विना अम्बिके स्पृहावतः तु कः कर्तुं क्षमते वचनं बुधः देवासुरैः अयं सिन्धुः मतितः समये क्वचित् विष्णुना विहितः भेदः सुधारत्नच्छलेन वै त्वया असौ कल्पितः शौरिः पालकत्वे जगद्गुरुः तेन लक्ष्मीः स्वयं लोभात् गृहीता अमरसुन्दरी ऐरावतः तथा इन्द्रेण पारिजाते अथ कामधुक् उच्चैश्रवाः सुरैः सर्वं गृहीतं वैष्णव इच्छया अनयं तादृशं कृत्वा जाता देवाः तु साधवः अन्यायिनः सुराः नूनं पश्य त्वं धर्मलक्षणं संस्थापिताः सुराः नूनं विष्णुना बहुमानिना नूनं दैत्याः पराभूवन् पश्य त्वं धर्मलक्षणं क्व धर्मः कीदृशो धर्मः क्व कार्यं क्व च साधुता कथयामि च कस्य अग्रे सिद्धं मैमांसिकं मतं
तार्किकाः युक्तिवादज्ञाः विधिज्ञाः वेदवादकाः उक्ताः स कर्तृकं विश्वं विवदन्ते जडात्मकाः कर्ता भवति चेत् अस्मिन् संसारे वितते किल विरोधः कीदृशः तत्र च एककर्मणि वैमितः वेदे न एकमतिः कस्मात् शास्त्रेषु अपि तथा पुनः न एकवाक्यं वचः तेषाम् अपि वेदविदां पुनः यतः स्वार्थपरं सर्वं जगत्स्थावरजङ्गमं निःस्पृहः कोऽपि संसारे न भवेत् न भविष्यति शशिना अथ गुरोः भार्या हृता ज्ञात्वा बलादपि गौतमस्य तथा इन्द्रेण जानता धर्मनिश्चयं गुरुणा अनुजभार्या च भुक्ता गर्भवती बलात् शप्तः गर्भगतः बालः कृतश्च अन्धः तथा पुनः विष्णुना च शिरच्छिन्नं राहोः चक्रेण वैबलात् विष्णुना च शिरच्छिन्नं राहोः चक्रेण वैबलात् अपराधं विना कामं तदा सत्त्ववथ अम्बिके पौत्रः धर्मवतां शूरः सत्यव्रतपरायणः यज्वादानपतिः शान्तः सर्वज्ञः सर्वपूजकः कृत्वा वामनं रूपं हरिणा चलवेदिना वञ्चितः सौबलिः सर्वं कृतं राज्यं पुरा किल तथापि देवान् धर्मस्थान् प्रवदन्ति मनीषिणः वदन्ति चाटुवादांश्च धर्मवादात् जयं गताः एवं ज्ञात्वा जगन्मातः यथा इच्छसि तदा कुरु शरणा दानवाः सर्वे जहि वा रक्ष वा पुनः श्रीदेवी उवाच सर्वे गच्छत पातालं तत्र वासं यथा ईप्सितं कुरुध्वं दानवाः सर्वे निर्भया गतमन्यवः कालः प्रतीक्ष्यः उष्माभिः कारणं स शुभे अशुभे निर्वेदपराणां हि सुखं सर्वत्र सर्वदा त्रैलोक्यस्य च राज्ये अपि न सुखं लोभचेतसां कृते अपि न सुखं पूर्णं सस्पृहाणां फलैः अपि तस्मात् त्यक्त्वा महीमेतां प्रयान्तो अद्य महीतलं मम आज्ञां पुरतः कृत्वा सर्वे विगतकल्मषाः व्यासो उवाच तच्छ्रुत्वा वचनं देव्याः तथा इति उक्त्वा रसातलं प्रणम्य दानवाः सर्वे गताः शक्ति अभिरक्षिताः अन्तर्ददे ततो देवी देवाः स्वभुवनं गताः त्यक्त्वा वैरं सिताः सर्वे ते तदा देवदानवाः एतदाख्यानमखिलं यः शृणोति वदति अथ सर्वदुःखविनिर्मुक्तः प्रयाति पदम् उत्तमम् इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां चतुर्थस्कन्धे देवी कथनेन दानवानां रसातलं प्रति गमनं नाम पञ्चदशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ षोडशोऽध्यायः। जनमेजय उवाच भृगुशापात् मुनिश्रेष्ठ हरेः अद्भुतकर्मणः अवताराः कथं जाताः कस्मिन् मन्वन्तरे विभो विस्तरात् वद धर्मज्ञ अवतार कथां हरेः पापनाशकरीं ब्रह्मन् श्रुतां सर्वसुखावहां व्यास उवाच शृणु राजन् प्रवक्ष्यामि अवतारान् हरेः यथा यस्मिन् मन्वन्तरे जाता युगे यस्मिन् नराधिप येन रूपेण यत्कार्यं कृतं नारायणेन वै तत्सर्वं नृपवक्ष्यामि संक्षेपेण तव अधुना धर्मस्य एव अवतारः अभूत् चक्षुषे मनुसंभवे नर नारायण धर्मपुत्रौ ख्यातौ महीतले अत वैवस्वताके अस्मिन् द्वितीये तु युगे पुनः दत्तात्रेय अवतारः अत्रेः पुत्रत्वम् अगमत् हरिः ब्रह्मा विष्णुः तथा रुद्रः त्रयः अमी देवसत्तमाः पुत्रत्वम् अगमत् देवाः तस्य अत्रेः भार्यया वृताः अनसूया अत्रिपत्नी च सतीनाम् उत्तमा सती यया सम्प्रार्थिता देवाः पुत्रत्वम् अगमन् त्रयः ब्रह्मा अभूत् सोमरूपस्तु दत्तात्रेयः हरिः स्वयं दुर्वासा रुद्ररूपः असौ पुत्रत्वं ते प्रपेदिरे नृसिंहस्य अवतारस्तु देवकार्यार्थसिद्धये चतुर्थे तु युगे जातः द्विधा रूपः मनोहरः हिरण्यकशिपोः सम्यक् वदाय भगवान् हरिः चक्रे रूपं नारसिंहं देवानां विस्मयप्रदं बलेः नियमन अर्थाय श्रेष्ठे त्रेतायुगे तथा चकार रूपं भगवान् वामनं कश्यपात् मुनेः चलयित्वा मखे भूपं राज्यं तस्य जहारः पाताले स्थापयामास बलिं वामनरूपदृक् युगे च एकोनविंशे अथ त्रयता आके भगवान् हरिः जमदग्निसुतः जातः रामः नाम महाबलः क्षत्रिय अन्तकरः श्रीमान् सत्यवादी जितेन्द्रियः
दत्तवान् मेदिनीं कृष्णां कश्यपाय महात्मने यो वै परशुराम आज्ञः हरेः अद्भुतकर्मणः अवतारस्तु राजेन्द्र कथितः पापनाशनः त्रेतायुगे रघोः वंशे रामः दशरथात्मजः नरनारायण अंशौ द्वौ जातौ भुवि महाबलौ अष्टाविंशे युगे शस्तौ द्वापरे अर्जुनशौरिणौ दराभार अवतारार्थं जातौ कृष्ण अर्जुनौ भुवि कृतवन्तौ महायुद्धं कुरुक्षेत्र अतिदारुणम् एवं युगे युगे राजन् अवतारा हरेः किल भवन्ति बहवः कामं प्रकृतेः अनुरूपतः प्रकृतेः अखिलं सर्वं वशम् एतत् जगत्त्रयं यथा इच्छति तथा एव इयं भ्रामयति अनिशं जगत् पुरुषस्य प्रियार्थं सा रचयति अखिलं जगत् सृष्ट्वा पुरा हि भगवान् जगत् एतत् चराचरं सर्वादिः सर्वगः च असौ दुर्ज्ञेयः परमः अव्ययः निरालम्बः निराकारः निःस्पृहश्च परात्परः उपादितः त्रिधा भाति यस्याः सा प्रकृतिः परा उत्पत्तिकालयोगात् सा भिन्ना भाति शिवा तदा सा विश्वं कुरुते कामं सा पालयति कामदा कल्पान्ते संहर्ति एव त्रिरूपा विश्वमोहिनी तया युक्तः असृजत् ब्रह्मा विष्णुः पाति तयान्वितः रुद्रः संहर्ते कामं तया सम्मिलितः शिवः सा च एव उत्पाद्य काकुस्थं पुरा वै नृपसत्तमं कुत्रचित् स्थापयामास दानवानां जयाय च एवम् अस्मिंश्च संसारे सुख दुःख अन्विताः किल भवन्ति प्राणिनः सर्वे विधितन्त्र नियन्त्रिताः इति श्रीमद्देवी भागवते महापुराणे अष्टादशसाहस्र्यां संहितायां चतुर्थस्कन्धे हरेः नाना अवतार वर्णनं नाम षोडशोऽध्यायः सर्वं जगदम्बार्पणमस्तु। सप्तदशोऽध्यायः जनमेजय उवाच वाराङ्गनाः त्वया आख्याता नरनारायण आश्रमे एकं नारायणं शान्तं कामयानाः स्मरातुराः सप्तकामः तदा जातः मुनिः नारायणश्च ताः निवारितः नरेण अथ भ्रात्रा धर्मविदा नृप किं कृतं मुनिना येन व्यसने समुपस्थिते ताभिः संकल्पितेन अथ कामार्तिभिः भृशं मुने शक्रेण उत्पादिताभिश्च बहुप्रार्थनया पुनः याचितेन विवाहार्थं किं कृतं तेन जिष्णुना इति एतत् श्रोतुमिच्छामि चरितं तस्य मोक्षदं नारायणस्य मे ब्रूहि विस्तरेण पितामह व्यास उवाच शृणु राजन् प्रवक्ष्यामि कथां तस्य महात्मनः धर्मपुत्रस्य धर्मज्ञ विस्तरेण वदामि ते सप्तकामः तु सन्दृष्टः नरेण अत यदा हरिः वारितः असौ समाश्वास्य मुनिः नारायणः तदा शान्तकोपः तदा उवाच ताः तपस्वी महामुनिः स्मितपूर्वम् इदं वाक्यं मधुरं धर्मनन्दनः अस्मिन् जन्मनि च चारु अङ्ग्यः कृतसङ्कल्पवान् अहम् आवाभ्यां च न कर्तव्यः सर्वथा दारसङ्ग्रहः तस्मात् गच्छन्तु त्रिदिवं कृपां कृत्वा मम उपरि धर्मज्ञाः न प्रकुर्वन्ति व्रतभङ्गं परस्य वै शृङ्गारे अस्मिन् रसे नूनं स्थायीभावः रतिः स्मृतः कथं करोमि सम्बन्धं तद् अभावे सुलोचनाः कारणेन विना कार्यं न भवेत् इति निश्चयः कविभिः कथितं शास्त्रे स्थायी भावः रसः किल धन्यः सुचारु सर्वाङ्गः स भाग्यो अहं धरातले प्रीतिपात्रं यतः जातः भवतीनाम् अकृत्रिमं भवतीभिः कृपां कृत्वा रक्षणीयं व्रतं मम भविष्यामि महाभागाः पतिरपि अन्यजन्मनि अष्टाविंशे विशालाक्ष्यः द्वापरे अस्मिन् धरातले देवानां कार्यसिद्ध्यर्थं प्रभविष्यामि सर्वथा तदा भवत्यः मद्धाराः प्राप्य जन्म पृथक् पृथक् भूपतीनां सुताः भूत्वा पत्नीभावं गमिष्यत इति आश्वास्य हरिः तास्तु प्रतिश्रुत्य परिग्रहं व्यसर्जयत् स भगवान् जग्मुश्च विगतज्वराः एवं विसर्जिताः तेन गताः स्वर्गं तदा अङ्गनाः शक्राय कथयामासुः कारणं सकलं पुनः आश्रित्य भगवान् स्थाभ्यः वृत्तान्तं तस्य विस्तरात् तुष्टाव तं महात्मानं नारीः दृष्ट्वा तथा उर्वशीः इंद्र उवाच अहोधैर्यं मुनेः कामं तथा एव च तपोबलं येन ऊर्वश्यः स्वतपसा तादृक्रूपाः प्रकल्पिताः इति स्तुत्वा प्रसन्न आत्मा बभूव सुरराट् ततः नारायणो अपि धर्मात्मा तपसि अभिरतः अभवत्
इति एतत् सर्वम् आख्यातं मुनेः वृत्तान्तम् अद्भुतं नारायणस्य सकलं नरस्य च महामुनेः तौ हि कृष्ण अर्जुनौ वीरौ भूभारहरणाय च जातौ तौ भरतश्रेष्ठ भृगोः शापवशात् इह राजोवाच कृष्ण अवतारचरितं विस्तरेण वदस्व मे सन्देहः मम चित्ते अस्ति तं निवारय मानद ययोः पुत्रत्वम् आपन्नौ हरि अनन्तौ महाबलौ देवकी वसुदेवौ तौ दुःखभाजौ कथं मुने कंसेन निगडे बद्धौ पीडितौ बहुवत्सरान् ययोः पुत्रः हरिः साक्षात् तपसा तोषितः अभवत् जातो असौ मथुरायां तु गोकुले स कथं गतः कंसं हत्वा द्वारवत्यां निवासं कृतवान् कथं पित्रादिसेवितं देशं समृद्धं पावनं किल त्यक्त्वा देशान्तरे अनार्ये गतवान् स कथं हरिः कुलं च द्विजशापेन कथम् उत्सादितं हरेः भार अवतारणं कृत्वा वासुदेवः सनातनः देहं मुमोच तरसा जगाम च दिवं हरिः पापिष्टानां च भारेण व्याकुला अभूत् च मेदिनी ते हताः वासुदेवेन पार्थेन अमितकर्मणा लुण्ठिताः यैः हरेः पत्न्यः ते कथं न निपातिताः भीष्मः द्रोणः तथा कर्णः बाक्लीकः अपि अथ पार्थिवः वैराटः अथ विकर्णश्च दृष्टद्युम्नश्च पार्थिवः सोमदत्त आदेः सर्वे निहताः समरे नृपाः तेषाम् उत्तारितः भारः च चौराणां न कृतः कथं कृष्णपत्न्यः कथं दुःखं प्राप्ताः प्रान्ते पतिव्रताः सन्देहो अयं मुनिश्रेष्ठ चित्ते मे परिवर्तते वसुदेवस्तु धर्मात्मा पुत्रदुःखेन तापितः त्यक्त्वान् स कथं प्राणान् अपमृत्युं जगामः पाण्डवाः धर्मसंयुक्ताः कृष्णे च निरताः सदा ते कथं दुःखभोक्तारः हि अभवन् मुनिसत्तम द्रौपदी च महाभागा कथं दुःखस्य भागिनी वेदी मद्यात् च सञ्जाता लक्ष्मी अंशसम्भवा किल सभायां सा समानीता रजो दोष समन्विता बाला दुःशासनेन अथ केशग्रहणकर्षिता पीडिता सिन्धुराज्ञा अथ वनं मध्यगता सती तथैव कीचकेन अपि पीडिता रुदती वृषं पुत्राः पञ्च एव तस्याः तु निहता द्रौणिना गृहे सुभद्रायाः सुतः युद्धे बाल एव निपातितः तथा च देवकीपुत्राः षट् कंसेन निषूदिताः समर्थेनापि हरिणा दैवं न कृतम् अन्यथा यादवानां तथा शापः प्रवासे निधनं पुनः कुलक्षयः तथा तीव्रः तत्पत्नीनां च लुण्ठनं विष्णुना च ईश्वरेण अपि साक्षात् नारायणेन च उग्रसेनस्य सेवा वै दासवत् सततं कृता सन्देहो अयं महाभाग तत्र नारायणे मुनौ सर्वजन्तुसमानत्वं व्यवहारे निरन्तरं हर्षशोकादयः भावाः सर्वेषां सदृशाः कथम् ईश्वरस्य हरेः जाता कथमपि अन्यथा गतिः तस्मात् विस्तरतः ब्रूहि कृष्णस्य चरितं महता अलौकिकेन हरिणा कृतं कर्म महीतले हताः आयुक्षये दैत्याः क्लेशेन महता पुनः क्व ऐश्वर्यशक्तिः प्रतिता हरिणा मुनिसत्तम रुक्मिणीहरणे नूनं गृहीत्वा अथ पलायनं कृतं हि वासुदेवेन चौरवत् चरितं तदा मथुरामण्डलं त्यक्त्वा समृद्धं कुलसम्मतं जरासन्धभयात् तेन द्वारकागमनं कृतं तदा केनापि न ज्ञातः भगवान् हरिरीश्वरः किञ्चित् प्रवूहि मे ब्रह्मन् कारणं व्रजगोपनं एते च अन्ये च बहवः सन्देहाः वासवीसुत नाशय अद्य महाभाग सर्वज्ञोऽसि द्विजोत्तम गोप्यः तथा एकः सन्देहः हृदयात् न निवर्तते पाञ्चाल्याः पञ्चभर्तृत्वं लोके किं न जुगुप्सितं सदाचारं प्रमाणं हि प्रवदन्ति मनीषिणः पशुधर्मः कथं तैस्तु समर्थैः अपि संश्रितः भीष्मेण अपि कृतं किं वा देवरूपेण भूतले गोलकौ तौ समुत्पाद्य यत्तु वंशस्य रक्षणं धर्मनिर्णयः कामं मुनिभिः परिदर्शितः येन केनापि उपायेन पुत्र उत्पादनलक्षणः इति श्रीमद्देवी भागवते महापुराणे अष्टादशसाहस्र्यां संहितायां चतुर्थस्कन्धे सुराङ्गनानां प्रति नारायणवरदानं नाम सप्तदशोऽध्यायः। श्रीहरये नमः।
अथ अष्टादशोऽध्यायः। व्यास उवाच शृणु राजन् प्रवक्ष्यामि कृष्णस्य चरितं महत् अवतारकारणं चैव देव्याः चरितमद्भुतं। द्यरा एकदा बर आक्रान्ता रुदती च अतिकर्षिता गोरूपधारिणी दीना भीता अगच्छत् त्रिविष्टपं पृष्ठा शक्रेण किं ते अद्य वर्तते भयमिति अथ केन वै पीडितासि त्वं किं ते दुःखं वसुन्धरे। तत् श्रुत्वा इला तदा उवाच शृणु देवेश मे अखिलं दुःखं पृच्छसि यत्त्वं मे भार आक्रान्तो अस्मि मानद। जरासन्धः महापापी मागधेषु पतिः मम शिशुपालः तथा चैद्यः काशीराजः प्रतापवान् रुक्मी च बलवान् कंसः नरकश्च महाबलः शाल्वः सौभपतिः क्रूरः केशी धेनुवत्सकौ सर्वे धर्मविहीनाश्च परस्परविरोधिनः पापाचाराः मदोन्मत्ताः कालरूपाश्च पार्थिवाः तैः अहं पीडिता शक्र भार आक्रान्त अक्षमा विभो किं करोमि क्व गच्छामि चिन्ता मे महती स्थिता पीडिता अहं वराह विष्णुना प्रभविष्णुना शक्र जानीहि हरिणा दुःखात् दुःखतरं गता यतो अहं दुष्टदैत्येन कश्यपस्य आत्मजेन वै हृता अहं हिरण्याक्षेन मग्ना तस्मिन् महार्णवे तदा सूकररूपेण विष्णुना निहतो अपि असौ उद्धृता अहं वराहेण स्थापिता हि स्थिरा कृता नो चेत् रसातले स्वस्था स्थिता स्यां सुख शायिनी न शक्तास्मि अद्य देवेश भारं वोढुं दुरात्मनाम् अग्रे दुष्टः सम् आयाति हि 28 तथा कलिः तदा अहं पीडिता शक्र गन्तास्मि आशु रसातलं तस्मात् त्वं देवदेवेश दुःखरूप अर्णवस्य च पारदः भव भारं मे हर पादौ नमामि ते। इन्द्र उवाच इले किं ते करोमि अद्य ब्रह्माणं शरणं व्रज अहं तत्र आगमिष्यामि स ते दुःखं हरिष्यति। तच्छ्रुत्वा त्वरिता पृथ्वी ब्रह्मलोकं गता तदा शक्रो अपि पृष्ठतः प्राप्तः सर्वदेव पुरस्सरः सुरभिम् आगतां तत्र दृष्ट्वा उवाच प्रजापतिः महीं ज्ञात्वा महाराज ध्यानेन समुपस्थितां कस्मात् रुदसि कल्याणी किं ते दुःखं वद अधुना पीडितासि वच केन त्वं पापाचारेण भूः वद। दरा उवाच कलिः आयाति दुष्टः अयं बिभेमि तद्भयात् अहं पापाचाराः प्रजाः तत्र भविष्यन्ति जगत्पते राजानश्च दुराचाराः परस्परविरोधिनः चौरकर्मरताः सर्वे राक्षसाः पूर्णवैरिणः तान् हत्वा नृपतीन् भारं हर मे अद्य पितामह पीडितास्मि महाराज सैन्यभारेण भूभृतां। ब्रह्मा उवाच न अहं शक्तः तथा देवी भार अवतरणे तव गच्छावः सदनं विष्णोः देवदेवस्य चक्रिणः स ते भार अपनोदं वै करिष्यति जनार्दनः पूर्वं मयापि ते कार्यं चिन्तितं सुविचार्य च तत्र गच्छ सुरश्रेष्ठ यत्र देवः जनार्दनः। व्यास उवाच इत्युक्त्वा वेदकर्ता असौ पुरस्कृत्य सुरांश्च जगाम विष्णुसदनं हंसारूढः चतुर्मुखः तुष्टाव वेदवाक्यैश्च भक्तिप्रवणमानसः। ब्रह्मा उवाच सहस्रशीर्षः त्वमसि सहस्राक्ष सहस्रपात् त्वं वेदपुरुषः पूर्वं देवदेवः सनातनः भूतपूर्वं भविष्यच्च वर्तमानं च यद्विभो अमरत्वं त्वया दत्तम् अस्माकं च रमापते एतावान् महिमा ते अस्ति को न वेत्ति जगत्त्रये त्वं कर्ता अपि अविता हन्ता त्वं सर्वगतिः ईश्वरः। व्यास उवाच इति ईडितः प्रभुः विष्णुः प्रसन्नः गरुडध्वजः दर्शनं च ददौ तेभ्यः ब्रह्मादिभ्यः अमलाशयः पप्रच्छ स्वागतं देवान् प्रसन्नवदनः हरिः। ततस्तु आगमने तेषां कारणं च सविस्तरं तम् उवाच अब्जजः नत्वा दरा दुःखं च संस्मरन् भार अवतरणं विष्णो कर्तव्यं ते जनार्दन भुवि धृत्वा अवतारं त्वं द्वापरान्ते समागमे हत्वा दुष्टान् नृपान् ऊर्व्याः हर भारं दयानिधे। विष्णुरुवाच न अहं स्वतन्त्र एव अत्र न ब्रह्मा न शिवः तथा न इन्द्रः अग्निर्न यमः त्वष्टा न सूर्यः वरुणः तथा योगमायावशे सर्वमिदं स्थावरजङ्गमं ब्रह्मादिस्तम्भपर्यन्तं ग्रथितं
गुणसूत्रतः यथा सा स्वेच्छया पूर्वं कर्तुमिच्छति सुव्रत तथा करोति सुहिता वयं सर्वे अपि तद्वशाः यदि अहं स्यां स्वतन्त्रः वै चिन्तयन्तु धिया किल कुतो अभवं मत्स्यवपुः कच्छपः वा महार्णवे तिर्यग्योनिषि को भोगः का कीर्तिः किं सुखं पुनः किं पुण्यं किं फलं तत्र क्षुद्रयोनिः योनिगतस्य मे कोलः वा अथ नृसिंहः वा वामनः वा अभवं कुतः जमदग्निसुतः कस्मात् सम्भवेयं पितामह नृशंसं वा कथं कर्म कृतवान् अस्मि भूतले शतजैः तु ह्रदान् सर्वान् पूरयेयं कथं पुनः तत्कथं जमदग्नेश्च पुत्रः भूत्वा द्विजोत्तमः क्षत्रियान् हतवान् आजौ निर्दयः गर्भगानपि रामः भूत्वा देवेन्द्र प्राविशत् दण्डकं वनं पदातिः चीरवासाश्च जटावल्कलवान् पुनः असहायः हि पातेयोः भीषणे निर्जनं वने कुर्वन् आकेटकं तत्र व्यचरं विगतत्रपः न ज्ञातवान् मृगं हैमं मायया पिहितः तदा उठजे जानकीं त्यक्त्वा निर्गतः तत्पदानुगः लक्ष्मणो अपि च तां त्यक्त्वा निर्गतः मत्पदानुगः वारितो अपि मया अत्यर्थं मोहितः प्राकृतैः गुणैः भिक्षुरूपं ततः कृत्वा रावणः कपटाकृतिः जहार तरसा रक्षः जानकीं शोककर्षितां दुःखार्तेन मया तत्र रुदितञ्च वने वने सुग्रीवेण च मित्रत्वं कृतं कार्यवशात् मया अन्यायेन हतः वाली शापाच्चैव निवारितः सहायान् वानरान् कृत्वा लङ्कायां चलितः पुनः बद्धोऽहं नागपाशैश्च लक्ष्मणश्च मम अनुजः विसञ्ज्ञौ पतितौ दृष्ट्वा वानराः विस्मयं गताः गरुडेन तदा आगत्य मोचितौ भ्रातरौ किल चिन्ता मे महती जाता दैवं किं वा करिष्यति हृतं राज्यं वने वासः मृतः तातः प्रिया हृता युद्धं कष्टं ददाति एवम् अग्रे किं वा करिष्यति प्रथमं तु महद्दुःखम् अराज्यस्य वनाश्रयं राजपुत्र्या अन्वितस्य एव धनहीनस्य मे सुराः वराटिकापि पित्रा मे न दत्ता वननिर्गमे पदातिः असहायो अहं धनहीनश्च निर्गतः चतुर्दश एव वर्षाणि नीतानि च तदा मया क्षात्रं धर्मं परित्यज्य व्याधवृत्त्या महावने दैवात् युद्धे जयः प्राप्तः निगतः असौ महासुरः आनीता च पुनः सीता प्राप्ता अयोध्या मया तथा वर्षाणि कतिचित् तत्र सुखं संसारसम्भवं प्राप्तं राज्यं च सम्पूर्णं कोसलान् अधितिष्ठता पुरा एवं वर्तमानेन प्राप्तराज्येन वैतदा लोक अपवादभीतेन त्यक्ता सीता वने मया कान्ता विरहजं दुःखं पुनः प्राप्तं दुरासदं पातालं सा गता पश्चात् दरां भित्त्वा दरात्मजा एवं रामावतारे अपि दुःखं प्राप्तं निरन्तरं परतन्त्रेण मे नूनं स्वतन्त्रः को भवेत् तदा पश्चात् कालवशात् प्राप्तः स्वर्गः मे भ्रातृभिः सह परतन्त्रस्य का वार्ता वक्तव्या विबुधेन वै परतन्त्रोऽपि अस्मि अहं नूनं पद्मयोने निशामय तथा त्वमपि रुद्रश्च सर्वे च अन्ये सुरोत्तमाः इति श्रीमद्भागवते महापुराणे अष्टादशसहस्रां संहितायां चतुर्थस्कन्धे ब्रह्माण्डं प्रति विष्णुवाक्यं नाम अष्टादशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ एकोनविंशोऽध्यायः। व्यास उवाच इत्युक्त्वा भगवान् विष्णुः पुनराह प्रजापतिं यन्मायामोहितः सर्वः तत्त्वं जानाति नो जनः वयं मायावृताः कामं न स्मरामः जगद्गुरुं परमं पुरुषं शान्तं सच्चिदानन्दम् अव्ययम् अहं विष्णुः अहं ब्रह्मा शिवो अहम् इति मोहिताः न जानीमः वयं दातः परं वस्तु सनातनं मायामोहितश्च अहं सदा वर्ते परात्मनः परवान् दारु पाञ्चाली मायिकस्य यथावशे भवतापि तथा दृष्टा विभूतिः तस्य च अद्भुता कल्पादौ भवयुक्तेन मयापि च सुधा अर्णवे मणिद्वीपे अथ मन्दारविटपे रासमण्डले समाजे तत्र सा दृष्टा श्रुता च वचसापि च तस्मात् तां परां शक्तिं स्मरन्तु अद्य सुराः शिवां सर्वकामप्रदां मायाम् आद्यां शक्तिं परात्मनः
व्यास उवाच इत्युक्ता हरिणा देवाः ब्रह्माद्याः भुवनेश्वरीं स्मस्मरुः मनसा देवीं योगमायां सनातनीं स्मृतमात्रा तदा देवी प्रत्यक्षं दर्शनं ददौ पाश अंकुश वर अभीतिधरा देवी जपारुणा दृष्ट्वा प्रमुदिताः देवाः तुष्टुवुः तां सुदर्शनां देवावूचुः ऊर्णनाभात् यथा तन्तुः विस्फुलिङ्गाः विभावसोः तथा जगत् एतद् अस्याः निर्गतं तां नता वयं यन्मायाशक्तिसंक्लृप्तं जगत् सर्वं चराचरं तां चितं भुवन अधीशां स्मरामः करुण अर्णवम् यद् अज्ञानात् भव उत्पत्तिः यत् ज्ञानात् भवनाशनं संविद्रूपां च तां देवीं स्मरामः सा प्रचोदयात् महालक्ष्मी च विद्महे सर्वशक्त्यै च धीमहि तन्नः देवी प्रचोदयात् मातर्नदा स्म भुवनार्तिहरे प्रसीद शं नः विदेहि कुरु कार्यम् इदं दयार्द्रे भारं हरस्व विनिहत्य सुरारिवर्गं मह्याः महेश्वरी सतां कुरु शं भवानी यदि अम्बुजाक्षी दयसे न सुरान् कदाचित् किं ते क्षमा रणमुखे असीशरैः प्रहर्तुम् एतत्त्वया एव गदितं नुनु यक्षरूपं धृत्वा तृणं दह हुताश पदा अभिलाषैः कंसः कुजः अथ यवनेन्द्रसुतश्च केशी बार्हरतः बक बखि कर शाल्व मुख्याः ये अन्ये तथा नृपतयः भुवि सन्ति तां त्वं हत्वा हरस्व जगतः वरम् आशुमातः ये विष्णुना न निगताः किल शङ्करेण ये वा विगृह्य जलजाक्षी पुरन्दरेण ते मुखं सुखकरं सुसमीक्षमाणाः संकेशरैः विनिहताः निजलीलया ते शक्तिं विना हरिहरप्रमुखाः सुराश्च न एव ईश्वराः विचलितुं तव देवदेवी किं धारणा विरहितः प्रभुः अपि अनन्तः धर्तुं धरां च रजनीशकल अवतंसे इन्द्र उवाच वाचा विना विधिः अलं भवति इह विश्वं कर्तुं हरिः किमु रमारहितः अतपातुं संहर्तुम् ईश उमया उज्जितः ईश्वरः किं ते ताभिः एव सखिताः प्रभवः प्रजेशाः विष्णुरुवाच कर्तुं प्रभुः न द्रुहिणः न कदाचन अहं न अपि ईश्वरः तव कलारहितः त्रिलोक्याः कर्तुं प्रभुत्वम् अनगे अत्र तथा विकर्तुं त्वं वै समस्तविभवेश्वरी भासिनूनं व्यास उवाच एवं स्तुता तदा देवी तान् आह विबुधेश्वरान् किं तत्कार्यं वदन्तु अद्य करोमि विगतज्वराः असाध्यम् अपि लोके अस्मिन् तत्करोमि सुर ईप्सितं शंसन्तु भवतां दुःखं दरायाश्च सुरोत्तमाः देवावूचुः वसुधा इयं पराक्रान्ता सम्प्राप्ता विबुधान् प्रति रुदति वेपमाना च पीडिता दुष्टभुभुजैः भार अपहरणं च अस्याः कर्तव्यं भुवनेश्वरी देवानाम् ईप्सितं कार्यं एतदेव अधुना शिवे गादितस्तु पुरा मातः त्वया महिषरूपद्भृत् दानवः अतिबलाक्रान्तः तत्सहायाश्च कोटिशः तथा शुम्भः निशुम्भश्च रक्तबीजः तथा अपरः चण्डमुण्डौ महावीर्यौ तथैव धूम्रलोचनः दुर्मुखः दुस्सहश्चैव कराळश्च अतिवीर्यवान् अन्ये च बहवः क्रूराः त्वया एव च निपातिताः तथा एव च सुरारींश्च जहि सर्वान् महेश्वरान् भारं हर दरायाश्च दुर्धरं दुष्टभुभुजां व्यास उवाच इत्युक्ता सा तदा देवी देवानाः अंबिका शिवा संप्रहस्य असितापाङ्गी मेघगम्भीरया गिरा श्रीदेवी उवाच मया इदं चिन्तितं पूर्वम् अंश अवतरणं सुराः भार अवतरणं चैव यथा स्यात् दुष्टभुभुजां मया सर्वे निहन्तव्या दैतेशाः ये महीभुजः मागधाद्याः महाभागाः स्वशक्त्या मन्दतेजसः भवद्भिः अपि स्वैः अंशैः अवतीर्य धरातले मच्छक्तियुक्तैः कर्तव्यं भार अवतरणं सुराः कश्यपः भार्यया सार्धं दिविजानां प्रजापतिः यादवानां
कुले पूर्वं भविता आनकदुन्दुभिः तथा एव भृगुशापात् वै भगवान् विष्णुः अव्ययः अंशेन भविता तत्र वसुदेवसुतः हरिः तदा अहं प्रभविष्यामि यशोदायां च गोकुले कार्यं सर्वं करिष्यामि सुराणां सुरसत्तमाः कारागारे गतं विष्णुं प्रापयिष्यामि गोकुले शेषं च देवकी गर्भात् प्रापयिष्यामि रोहिणी मच्छक्त्या उपचितौ तौ च कर्तारौ दुष्टसंक्षयं दुष्टानां भुभुजां कामं द्वापरान्ते सुनिश्चितम् इन्द्र अंशो अपि अर्जुनः साक्षात् करिष्यति बलक्षयं धर्मांशो अपि महाराजः भविष्यति युधिष्ठिरः वायु अंशः भीमसेनः च अश्विनी अंशौ च यमौ अपि वसोः अंशो अथ गाङ्गेयः करिष्यति बलक्षयं व्रजन्तु च भवन्तः अद्य धरा भवतु सुस्थिरा भार अवतरणं नूनं करिष्यामि सुरोत्तमाः कृत्वा निमित्तमात्रान् तान् स्वशक्त्या अहं न संशयः कुरुक्षेत्रे करिष्यामि क्षत्रियाणां च संशयम् असूया ईर्ष्या मतिः तृष्णा ममता अभिमता स्पृहा जिगीषा मदनः मोहः दोषैः नङ्क्ष्यन्ति यादवाः ब्राह्मणस्य च शापेन वंशनाशः भविष्यति भगवानपि शापेन त्यक्षति एतत् कलेवरं भवन्तः अपि निज अङ्गैः च सहायाः शार्ङ्गधन्वनः प्रभवन्तु स नारीकाः मथुरायां च गोकुले व्यास उवाच इत्युक्त्वा अन्तर्ददे देवी योगमाया परमात्मनः सुधरा वै सुराः सर्वे जग्मुः स्वानि आलयानि च सधरा वै सुराः सर्वे जग्मुः स्वानि आलयानि च धरापि सुस्थिरा जाता तस्या वाक्येन तोषिता ओषधि विरुद्ध उपेता बभूव जनमेजय प्रजाश्च सुखिनः जाताः द्विजाश्च आपुः महोदयं सन्तुष्टाः मुनयः सर्वे बभूवुः धर्मतत्पराः इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रनाम संहितायां चतुर्थस्कन्धे देवान् प्रति देवी वाक्यवर्णनं नाम 19विंशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ विंशोऽध्यायः। व्यास उवाच शृणु भारत स्वच्छामि भार अवतरणं तथा कुरुक्षेत्रे प्रभासे च क्षपितं योगमायया यदुवंशे समुत्पत्तिः विष्णोः अमिततेजसः भृगुशापप्रतापेन महामायाबलेन च क्षितिभार समुत्थार निमित्तम् इति मे मतिः मायया विहितः योगः विष्णोः जन्मधरातले किं चित्रं नृपदेवी सा ब्रह्म विष्णु सुरानपि नर्तयति अनिशं माया त्रिगुणान् अपरान् किमु गर्भवास उद्भवं दुःखं विण्मूत्र स्नायु संयुतं विष्णोः आपादितं सम्यक् यया विगतलीलया पुरा राम अवतारे अपि निर्जराः वानराः कृताः विदितं ते यथा विष्णुः दुःखपाशेन मोहितः अहं मम इति पाशेन सुदृढेन नराधिप योगिनः मुक्तसङ्गाश्च भुक्तिकामाः मुमुक्षवः तामेव समुपासन्ते देवीं विश्वेश्वरीं शिवां यद्भक्तिलेश अंश लेश लवांशकं लब्ध्वा मुक्तः भवेत् जन्तुः तां न सेवेत को जनः भुवनेशी इति एव वक्त्रे ददाति भुवनत्रयं मां पाहि इति अस्य वचसः देय अभावात् ऋणा अन्विता विद्या अविद्या इति तस्या द्वे रूपे जानीहि पार्थिव विद्यया मुच्यते जन्तुः बध्यते अविद्यया पुनः ब्रह्मा विष्णुश्च रुद्रश्च सर्वे तस्या वशा अनुगाः अवताराः सर्व एव यन्त्रिता इव दामभिः कदाचित् च सुखं भुङ्क्ते वैकुण्ठे क्षीरसागरे कदाचित् कुरुते युद्धं दानवैः बलवत्तरैः हरिः कदाचित् यज्ञान् वै विततान् प्रकरोति च कदाचित् च तपः तीव्रं तीर्थे चरति सुव्रत कदाचित् शयने शेते योगनिद्राम् उपाश्रितः न स्वतन्त्रः कदाचित् च भगवान् मधुसूदनः तथा ब्रह्मा तथा रुद्रः तथा इन्द्रः वरुणः यमः कुबेर अग्नि रवि इन्दु च तथा अन्ये सुरसत्तमाः मुनयः सनकाद्याः च वशिष्ठाद्याः तथा अपरे सर्वे अम्बावशकाः नित्यं पाञ्चालीव नरस्य च नसी प्रोता यथा गावः विचरन्ति वशानुगाः तथैव देवताः सर्वाः कालपाशनियन्त्रिताः हर्षशोकादयः भावाः निद्रातन्द्र आलसादयः सर्वेषां सर्वदा राजन् देहिनां देहसंशिताः अमरा निर्जराः प्रोक्ताः देवाश्च ग्रन्थकारकैः अभिधानतः च अर्थतः च न ते नूनं
तादृशाः क्वचित् उत्पत्तिस्थितिनाशाख्याः भावाः येषां निरन्तरम् अमराः ते कथं वाच्या निर्जराश्च कथं पुनः कथं दुःख अभिभूताः वा जायन्ते विबुधोत्तमाः कथं देवाश्च वक्तव्या व्यसने क्रीडनं कथं क्षणात् उत्पत्तिनाशश्च दृश्यते अस्मिन् न संशयः जलजानां च कीटानां मशकानां तथा पुनः उपमा न कथं च येषाम् आयुषः अन्ते मराः स्मृताः ततो वर्ष आयुषश्चापि शतवर्ष आयुषः तथा मनुष्याः हि अमराः देवाः तस्मात् ब्रह्मा परः स्मृतः रुद्रः तथा विष्णुः क्रमशश्च भवन्ति हि नश्यन्ति क्रमशश्चैव वर्धन्ति च उत्तरोत्तरं नूनं देहवतः नाशः मृतस्य उत्पत्तिः एव च चक्रवद्भ्रमणं राजन् सर्वेषां न अत्र संशयः मोहजाल आवृतः जन्तुः मुच्यते न कदाचन मायायां विद्यमानायां मोहजालं न नश्यति उत्पत्तिकाल उत्पत्तिः सर्वेषां नृप जायते तथैव नाशः कल्पान्ते ब्रह्मादीनां यथाक्रमं निमित्तं यस्तु यन्नाशे स घातयति तं नृप न अन्यथा तद् भवेत् नूनं विधिना निर्मितं तु यत् जन्म मृत्यु जरा व्याधि दुःखं वा सुखमेव च वा तथा एव भवेत् कामं न अन्यथा इह विनिर्णयः सर्वेषां सुखदौ देवौ प्रत्यक्षौ शशिभास्करौ न नश्यति तयोः पीडा क्वचित् तद् वैरिसम्भवा भास्करस्य सुतः मन्दः क्षयी चन्द्रः कलङ्कवान् पश्य राजन् विदेहे सूत्रं दुर्वारं महतामपि वेदकर्ता जगत्स्रष्टा बुद्धिदः तु चतुर्मुखः सोऽपि विक्लवतां प्राप्तः दृष्ट्वा पुत्रीं सरस्वतीं शिवस्यापि मृता भार्या सती दग्धा कळेवरं सोऽभवद्दुःखसन्तप्तः कामार्तश्च जन आर्तिः कामाग्निदग्धदेहस्तु कालिन्द्यां पतितः शिवः सापि श्यामजला जाता निदागवशात् नृप कामार्तः रममाणस्तु नग्नः सोऽपि भृगोः वनं गतः प्राप्तो अथ भृगुणा शप्तः कामातुरो वृषं पततु अद्यैव ते लिङ्गं निर्लज्ज इति वृषं किल पपौ च अमृतवापीं च दानवैः निर्मितां मुदे इन्द्रः अपि च वृषः भूत्वा वाहनत्वं गतः क्षितौ आद्यस्य सर्वलोकस्य विष्णोः एव विवेकिनः सर्वज्ञत्वं गतः कुत्र प्रभुशक्तिः कुतो गता यद् हेम मृग विज्ञानं न ज्ञातं हरिणा किल राजन् मायाबलं पश्य रामो हि काममोहितः रामः विरहसन्तप्तः रुरोध वृषमातुरः ये अपृच्छत् पादपान् मूढः क्व गता जनकात्मजा भक्षिता वा हृता केन रुदन् उच्चतरं ततः लक्ष्मण अहं मरिष्यामि कान्ताविरह दुःखितः त्वं चापि मम दुःखेन मरिष्यसि वने अनुज आवयोः मरणं ज्ञात्वा माता मम मरिष्यति शत्रुघ्नो अपि अति दुःखार्थः कथं जीवितुम् अर्हति सुमित्रा जीवितं जह्यात् पुत्रव्यसनकर्षिता पूर्णकामा अथ कैकेयी भवेत् पुत्रसमन्विता हा सीते क्व गतासि त्वं मां विहाय स्मरातुरा ये हि मृगशावाक्षी मां जीवय कृशोदरी किं करोमि क्व गच्छामि त्वद् अधीनं च जीवितं समाश्वासय दीनं मां प्रियं जनकनन्दिनी एवं विलपता तेन रामेण अमिततेजसा वने च भ्रमता न ईक्षिता जनकात्मजा शरण्यः सर्वलोकानां रामः कमललोचनः शरणं वानराणां च गतः माया विमोहितः सहायान् वानरान् कृत्वा भवन्द वरुणालयं जगान रावणं वीरं कुम्भकर्णं महोदरम् आनीय च ततः सीतां रामः दिव्यम् अकारयत् सर्वज्ञोऽपि हतां मत्वा रावणेन दुरात्मना किं ब्रवीमि महाराज योगमायाबलं महत् यया विश्वमिदं सर्वं भ्रामितं भ्रमते किल एवं नाना अवतारे अत्र विष्णुः शापवशं गतः करोति विविधाः चेष्टाः दैवादीनः सदैव हि तव अहं कथयिष्यामि कृष्णस्यापि विचेष्टितं प्रभवं मानुषे लोके देवकार्यार्थसिद्धये कालिंदी पुलिने रम्ये हि आसीत् मधुवनं पुरा लवणः मधुपुत्रस्तु तत्र आसीत् दानवः बली द्विजानां दुःखदः पापः वरदानेन गर्वितः निगतो असौ महाभाग लक्ष्मणस्य अनुजेन च वै शत्रुघ्नेन अथ संग्रामे तं निहत्य मदोत्कटं वासिता मथुरा नाम पुरी परमशोभना
स तत्र पुष्कराचौ द्वौ पुत्रौ शत्रुनिषूदनः निवेश्य राजे मतिमान् काले प्राप्ते दिवं गतः सूर्यवंशक्षये तां तु यादवाः प्रतिपेदिरे मथुरां मुक्तिदां राजन् ययाति तनयः पुरा शूरसेन अभिदः शूरः तत्र अभूत् मेदिनीपतिः मातुरान् शूरसेनांश्च बुभुजे विषयान् नृप तत्र उत्पन्नः कश्यप अंशः शापाच्च वरुणस्य वै वसुदेवः अतिविख्यातः शूरसेनसुतः तदा वैश्यवृत्तिरतः सो अभूत् मृते पितरि माधवः उग्रसेनः बभूव अथ कंसः तस्य आत्मजः महान् अदितिः देवकी जाता देवकस्य सुता तदा शापाद्वै वरुणस्य अथ कश्यप अनुगता किल दत्ता सा वसुदेवाय देवकेन महात्मना विवाहे रचिते तत्र वागभूत् गगने तदा कंस महाभाग देवकी गर्भसम्भव अष्टमस्तु सुतः श्रीमान् तव हन्ता भविष्यति तच्छ्रुत्वा वचनं कंसः विस्मितः अभूत् महाबलः देववाचं तु तां मत्वा सत्यां चिन्ताम् अवाप सः किं करोमि इति संचिन्त्य विमर्शम् अकरोत् तदा निगत्य येनां न मे मृत्युः भवेत् अद्य एव सत्वरम् उपायः न अन्यथा च अस्मिन् कार्ये मृत्युभयावहे इयं पितृश्वसा पूज्या कथं हन्मि इति अचिन्तयत् पुनर्विचारयामास मरणं मे अस्ति अहो स्वसा पापेन अपि प्रकर्तव्या देहरक्षा विपश्चिता प्रायश्चित्तेन पापस्य शुद्धिः भवति सर्वदा प्राणरक्षा प्रकर्तव्या बुधैः अपि येन सा तथा विचिन्त्य मनसा कंसः खड्गमाधाय सत्वरः जग्राह तां वरारोहां केशेषु आकृष्य पापकृत् कोशात् खड्गम् उपाकृष्य हन्तु कामः दुराशयः पश्यतां सर्वलोकानां नव ऊढां तां चकर्षः हन्यमानां च तां दृष्ट्वा हाहाकारः महानभूत् वसुदेव अनुगाः वीराः युद्धाय उद्यतकार्मुकाः मुञ्च इति प्रोचुः तं ते तदा अद्भुतसाहसाः कृपया मोचयामासुः देवकीं देवमातरं तद्युद्धम् अभवत् घोरं वीराणां च परस्परं वसुदेवसहायानां कंसेन स महात्मना वर्तमाने तदा युद्धे दारुणे लोमहर्षणे कंस निवारयामासुः वृद्धाः ये यदुसत्तमाः पितृश्वसा इयं ते वीर पूजनीया च बालिशा न हन्तव्या त्वया वीर विवाह उत्सवसङ्गमे स्त्रीहत्या दुस्सहा वीर कीर्तिग्नि पापकृत्तमा भूतभाषितमात्रेण न कर्तव्या विजानता अन्तर्हितेन केनापि शत्रुणा तव च अस्य वा उदिता इति कुतः न स्यात् वाग् अनर्थकरी विभो यशसः ते विघाताय वसुदेवगृहस्य च हरिणा रचिता वाणी गुणमाया विदा नृप बिभेषि वीरः त्वं भूत्वा भूतभाषित भाषया यशो मूलविघातार्थम् उपायः तु हरिणा कृतः पितृश्वसा न हन्तव्या विवाहसमये पुनः भवितव्यं महाराज भवेत् च कथम् अन्यथा एवं तैः बाध्यमानो असौ निवृत्तः न अभवत् यदा तदा तं वसुदेवः अपि नीतिज्ञः प्रत्यभाषत कंस सत्यं ब्रवीमि अद्य सत्य आधारं जगत्त्रयं दास्यामि देवकी पुत्रान् उत्पन्नान् तव सर्वशः जातं सुतं तुभ्यं न दास्यामि यदि प्रभो कुम्भीपाके तदा घोरे पतन्तु मम पूर्वजाः श्रुत्वाथ वचनं सत्यं पौरवाः ये पुरस्थिताः ऊचुस्ते त्वरिताः कंस साधु पुनः न मिथ्या भाषते क्वापि वसुदेवः महामनाः केशं मुञ्च महाभाग स्त्रीहत्या पातकं तदा व्यास उवाच एवं प्रबोधितः कंसः यदुवृद्धैः महात्मभिः क्रोधं त्यक्त्वा स्थितः तत्र सत्यवाक्य अनुमोदितः ततो दुन्दुभयो नेदुः वादित्राणि च सस्वनुः जयशब्दस्तु सर्वेषाम् उत्पन्नः तत्र संसदि प्रसाद्य कंसं प्रतिमोच्य देवकी महायशाः शूरसुतः तदानीं जगामगेहं स्वजन अनुवृत्तः नव ऊढया वीतभयः तरस्वी इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां चतुर्थस्कन्धे कृष्ण अवतारकथा उपक्रमवर्णनं नाम 20ोऽध्यायः। सर्वं जगदम्बार्पणमस्तु।